वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघुमञ्जूषायाम् 11 पाठः भवति धात्वर्थ निरूपणम्। अयं धात्वर्थ निरूपणे प्रथमः पाठः भवति। तत्र भूषणकार मतं नागेश मतं च इति अस्माकं पाठ्यांशस्य नाम। अत्र प्रतिपाद्यमानाः विषयाः सन्ति भूषणकार मतं धात्वर्थ विषये, ततः फललक्षणं, व्यापारलक्षणं, व्यापार मुख्य विशेषक शाब्दबोधे प्रमाणं, ततः नागेशभट्टस्य मतम्। एते अंशाः विस्तरेण पाठे अस्मिन् अस्माभिः विचार्यन्ते। एतावता पाठेषु भवद्भिः शाब्दबोध विषये विशिष्य पठितं। तत्र शब्दे उच्चरिते कश्चित् बोधो जायते, स एव शब्दात् जायमानः बोधः शाब्दबोधः इत्युच्यते। तत्र भिन्न भिन्न शाब्दबोधं प्रति शक्ति लक्षणा व्यंजनाख्य वृत्तित्रयं कारणं, तथैव आकांक्षा योग्यता आसक्ति तात्पर्याणि च सहकारी कारणानि इत्येतत् सर्वं प्रतिपादितम्। मध्ये स च शब्दः वृत्त्याश्रयः स्फोटात्मकः इत्यतः स्फोट प्रकरणे स्फोट विषये अपि चर्चा कृता। अत्र इदानीं विचार्यते यत् सर्वेषां शब्दानां, यतोहि स्फोट प्रकरणे शब्दः वृत्त्याश्रयः शब्दः इत्युक्तं, तर्हि सर्वेषां शब्दानां धातुयोनित्वम् आमनन्ति शब्दतत्त्वविदः। तत्र केचित् शाब्दिकाः विशिष्य शाकटायनादयः सर्वान् शब्दान् व्युत्पन्नान् इति मत्वा तेषां धातुयोनित्वम् अङ्गीकुर्वन्ति। अत्र प्रमाणं निरुक्तकृत यास्कवचनं नामाख्यात जानीति शाकटायनो नैरुक्त समयश्च इति वर्तते। तत्र यास्केन उक्तं तत्र निरुक्ते नामाख्यात जानीति शाकटायनो नैरुक्त समयश्च इति, अपरे तु नहि सर्वाणि नामाख्यातजानि मन्यन्ते नैरुक्ते गार्ग्योऽपि इति। भगवान् पाणिनिस्तु केचित् व्युत्पन्नाः धातुजाः केचित् अव्युत्पन्नाः रूढाः इति कथयति। एवमेव उणादयो बहुलमिति सूत्रे भाष्ये सर्वं नाम च धातुजमाः निरुक्ते व्याकरणे शकटस्य च तोकं, तोकं नाम अपत्यम् इति वचनेन समेषां शब्दानां धातुमूलत्वम् उक्तं शाकटायनादि मते। तदेव मनसि कृत्य परमलघुमञ्जूषाकारः धात्वर्थ निरूपणे मीमांसक नैयायिकादीनां मतानुवादपूर्वकं तन्मतखण्डनात् प्राक् च आदौ प्रतिजानीते सकल शब्द मूलभूतत्वात् धात्वर्थो निरूप्यते इति प्रथमं वाक्यं भवति प्रतिज्ञावाक्यं। सकल शब्द मूलभूतत्वात्, सकल शब्द मूलभूतत्वात् इत्यत्र का पृष्ठभूमिः इति अस्माभिः निरूपितम्। एवञ्च धात्वर्थ निरूपणाख्ये पाठेऽस्मिन् मुख्यतया प्रतिपादनीयांशः भवति नागेशमतं। तत्रापि स्वनिरूपणात् प्राक् ग्रन्थकारः भूषणकारादि वैयाकरणानां मतानुसारेण धात्वर्थं निरूपयति। भवतां धात्वर्थ विषये सम्यक् परिचयः भवतु संग्रहेण इति शास्त्रकाराणां भिन्न शास्त्रकाराणां भिन्नानि मतानि सन्ति धात्वर्थ विषये। तानि एकत्र संगृह्य किञ्चित् कथयामि, तदनन्तरं वयं क्रमेण गच्छामः। धात्वर्थ विषये समेषामपि शास्त्रकाराणां मतैक्यं नास्ति। अतः समेषां मतानां विस्तरेण प्रतिपादनात् पूर्वं तत्तच्छास्त्रकार मते धात्वर्थ स्वरूपं किम् इति संक्षेपेण जानीमः।
तत्र आदौ मीमांसकाः किं वदन्ति इति प्रतिपादयामि। फलमात्रं धात्वर्थः, व्यापारः आख्यातप्रत्ययार्थः इति ते कथयन्ति। फलमात्रं धात्वर्थः, व्यापारः आख्यातप्रत्ययार्थः, शाब्दबोधे आख्यातार्थ व्यापारस्य प्राधान्यं। यथा देवदत्तः पचति इत्यत्र देवदत्ताभिन्नेककर्तृक वर्तमानकालिक विक्लत्यनुकूलो व्यापारः इति बोधः तेषां मते। प्राचीन नैयायिकास्तु धातोरर्थः व्यापारमात्रं, विक्लित्तिः फलं द्वितीयायाः अर्थः, शाब्दबोधे प्रथमान्तार्थस्य प्राधान्यम् इति कथयन्ति। नव्यनैयायिकानां कश्चन भेदः। नव्यनैयायिकाः फलव्यापारौ धात्वर्थः नाम फलावच्छिन्न व्यापारः इत्यर्थः। प्राचीननैयायिकानां धातोरर्थः व्यापारमात्रम् आसीत्, जागरूकतया जानन्तु। नव्यनैयायिकाः फलव्यापारौ धात्वर्थः इति कथयन्ति। शाब्दबोधे प्रथमान्तार्थस्य प्राधान्यं, तेन देवदत्तः ओदनं पचति इत्यत्र ओदनकर्मक विक्लत्यनुकूल व्यापारानुकूल कृतिमान् देवदत्तः इति बोधः भवति। प्राचीन वैयाकरणास्तु नाम दीक्षितादयः फलव्यापारौ धात्वर्थः, आख्यातार्थः तिङर्थः कर्तृकर्माश्रयः, फले व्यापारे च खण्डशः शक्तिः एकवृन्तगत फलद्वय न्यायेन। शाब्दबोधे व्यापारस्य प्राधान्यं, तेन देवदत्तः ओदनं पचति इत्यतः देवदत्ताभिन्नैककर्तृक ओदन कर्मक वर्तमानकालिक विक्लत्यनुकूलो व्यापारः इति बोधो भवति। प्राचीनानां मते कर्तृवाच्यस्थले कर्मवाच्यस्थले च शाब्दबोधे व्यापारस्यैव प्राधान्यं, तेन समानो बोधः देवदत्तेन ओदनः पच्यते इत्यत्रापि। नव्याः नागेशादयस्तु फलव्यापारौ धात्वर्थः इति तु स्वीकुर्वन्ति। विशिष्टा शक्तिः स्वीक्रियते तैः, तथा च फलावच्छिन्न व्यापारः व्यापारावच्छिन्न फलं धात्वर्थः इति तेषां मतं। कर्तृप्रत्ययस्थले फलविशिष्ट व्यापार विशेष्यकः, कर्मप्रत्ययस्थले व्यापार विशिष्ट फल विशेष्यकः शाब्दबोधः इति भेदः प्राचां नव्यानां च। एवञ्च देवदत्तः ओदनं पचति इत्यत्र प्राचीनानां नव्यानां च समानः शाब्दबोधः नाम कर्तरिस्थले। परन्तु देवदत्तेन ओदनः पच्यते इत्यत्र कर्मवाच्यस्थले नव्यानां मते देवदत्तवृत्ति वर्तमानकालिक व्यापारजन्या ओदननिष्ठा विक्लित्तिः इति बोधः भवति इति अयं भेदः भवद्भिः ज्ञातव्यः। तत्र भूषणकारमतम् आदौ अनूद्यते। कौण्डभट्टः भट्टोज्जीदीक्षितकृत वैयाकरण मतोन्मज्जनाख्य कारिका ग्रन्थस्य व्याख्यारूप स्वकीये भूषणसाराख्ये ग्रन्थे धात्वर्थं निरूपयति। तदेव अत्र अनूदितं परमलघुमञ्जुषाकारेण। तत्रोक्तं फलव्यापारयोः धातुः आश्रयेतु तिङस्मृताः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। इत्यनया कारिकया स्वसिद्धान्तः उपस्थापितः दीक्षितेन। तदैव अनुसृतं कौण्डभट्टेनापि। तदित्थं फलानुकूलो यत्नसहितो व्यापारः अर्थः। धात्वर्थः फलानुकूलो यत्नसहितः व्यापारः इति। अयमर्थः फलानुकूलः नाम फलं व्यापारजन्यं विक्लित्यादि तस्यानुकूलः साधकः इत्यर्थः। यत्नसहितः इत्यस्य विवरणं, यत्नः नाम कृतिः, व्यापारस्य हेतुः, तेन सहितः व्यापारः नाम धात्वर्थफलजनकत्वे सति धातुवाच्यत्वम् इति परिभाषितः। पाचनादिरूपः अग्रे वक्ष्यमाणः धात्वर्थः इति कथ्यते। अत्र फलानुकूलो यत्नसहितः इति कथनेन यत्नः नाम कृतिः आख्यातार्थः इति नैयायिकमतम्, अनन्तरं भावना नाम यत्नः आख्यातार्थः इति मीमांसकमतं च निराकृतम्। फलानुकूलो यत्नसहितो व्यापारः इति कथनेन तत्र फलव्यापारयोः इति द्विवचन निर्देशेन फले व्यापारे च धातोः पृथक् शक्तिः न तु फलावच्छिन्न व्यापारे एका शक्तिः। विशिष्ट शक्ति स्वीकारे
तण्डुलं पचति इत्यादौ तण्डुलस्य, चैत्रेण तण्डुलः पच्यते इत्यादौ व्यापारे चेत्रस्य च अन्वयः न स्यात्। पदार्थः पदार्थेन अन्वेति न तु पदार्थेकदेशेन इति न्यायेन। अतः एकव्रन्तगत फलद्वय न्यायेन फले व्यापारे च धातोः पृथक् शक्तिः अंगीकार्या इति भूषणकारस्य मतम्। मध्ये फलं व्यापारः इत्येतानि पदानि आगतानि, तस्मात् फललक्षणं कथ्यते प्रसंगात्। धात्वर्थो नाम फलानुकूलः यत्नसहितः व्यापारः इत्युक्तं, तत्र कीदृशं फलं ग्राह्यं वस्तुतः? किं स्वरितयितः कर्तृभिप्राये क्रियाफले इति सूत्रे यमर्थमुद्दिश्य धात्वर्थक्रियायां प्रवृत्तिः तत्फलं लौकिकं, यथा स्वर्गमुद्दिश्य यागो विधीयते इति स्वर्गादि प्राप्तिः तत्क्रियायाः फलत्वेन उच्यते। यथोक्तं हरिणापि यस्यार्थस्य प्रसिद्ध्यर्थम् आरभन्ते पचादयः तत्प्रधानं फलं तेषां न लाभादि प्रयोजनम् इति कारिका वाक्यपदीये वर्तते। एवञ्च अत्र एतादृश फलस्वीकारात् सकर्मक अकर्मकत्व व्यवस्थाया उच्छेदः स्यात्। अतः पारिभाषिक फलमेव ग्राह्यं न तु लौकिकम्। तत्र पारिभाषिक फलं नाम कीदृशं भवति, तल्लक्षणं कथं भवति इति ग्रन्थकारः स्वयं कथयति। तद्धात्वर्थ जन्यत्वे सति कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं फलत्वम् इति। किमस्ति? तद्धात्वर्थ जन्यत्वे सति कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं फलत्वम् इति फललक्षणम् उक्तम्। तत्र लक्षणे विभागजन्य संयोगादि रूपे पतत्यादि धात्वर्थे विभाग संयोगयोः फलत्ववारणाय उभयं कर्म प्रत्यय समभिव्याहारे तु फलस्य विशेष्यता। तत्र एकत्र अस्य लक्षणसमन्वयं पश्यामः, ततः दलसार्थक्यं विचारयामः, तेन इतोपि भवतां स्पष्टप्रतीतिः भवति लक्षणस्य समन्वयेन। तत्र फलव्यापारयोरित्यत्र फलं प्रति व्यापारः प्रधानं, प्रधानमित्यस्य प्राधान्यवत् इत्यर्थः। तथा सति फलनिरूपित प्राधान्यतावान् व्यापारः फलञ्च तद्विशेषणम्। फलस्य विशेषणत्वात् प्रकारता इति व्यापारस्य च प्राधान्यात् विशेष्यता इति फलितम्। तेन फलनिरूपित विशेष्यतावान् व्यापारः इति आयातम्। एतद् भवतां फललक्षणे समन्वयं कर्तुम् उपयोगाय भवति इत्यतः विवरणं दत्तं। नाम कुत्र विशेषणता, कुत्र प्रकारता अस्ति, कुत्र विशेष्यता अस्ति इत्यादिकम्। अस्तु, प्रकृते तण्डुलं पचति इत्यत्र समन्वयं कुर्मः। नाम तद्धात्वर्थ इत्युक्तं खलु, तत्र तद्धातुः नाम प्रकृतपच्यादिधातुः, तदर्थो यो व्यापारः नाम पाकानुकूलः फूत्कारादि व्यापारः तज्जन्यत्वे सति, फूत्कारादि व्यापार जन्यत्वे नाम विक्लुप्तिरूप फले तज्जन्यत्वे सति तद्धात्वर्थ फूत्कारादि व्यापार निष्ठाया विशेष्यता। व्यापारः प्रधानमित्युक्तं खलु, तस्मात् व्यापार निष्ठाया विशेष्यता तन्निरूपिताया प्रकारता सा तद्धात्वर्थ व्यापारजन्यं यत् फलं विक्लिप्तिः तस्मिन् विक्लिप्तो वर्तते इति कृत्वा लक्षण समन्वयः जातः। एतत् कर्तृप्रत्यय समभिव्याहार स्थले नाम देवदत्तः तण्डुलं पचति इत्यत्र कर्तरिलकारेण तिङा कर्ताभिधीयते। एतादृश स्थले कर्तरि तिङः सहोच्चरित स्थले इत्यर्थः। कर्म प्रत्यय समभिव्याहार स्थले तु फलस्य विशेष्यता इति बोध्यम्। यतः कर्मवाच्य स्थले व्यापारजन्यत्वेन केवलं विशेष्यता एव। कर्मवाच्ये हि आख्यातस्य कर्म एव विषयः न कर्ता। तेन कर्मणः प्राधान्येन फलस्य विशेष्यत्वमेव न तु विशेषणत्वम्। समुदितार्थस्य कर्तृवाच्ये फलस्य विशेषणत्वं, व्यापारस्य विशेष्यत्वं, तद्विपरीतं कर्मवाच्ये फलस्य विशेष्यत्वं, व्यापारस्य विशेषणत्वम् इति। अत्र जन्यताया उक्ता मध्ये तद्धात्वर्थजन्यत्वे सति इति दले तत्र जन्यता आरोपिता अनारोपिता च भवति। तेन किं फलम् इत्युक्ते किं लब्धं तथा कथनेन ईश्वरस्तिष्ठति पत्येष्येते
इत्यादौ वास्तविकजन्यतायाः अभावेपि आरोपितजन्यत्वमादाय लक्षणसमन्वयः कर्तुं शक्यते। ईश्वरस्थितेः पत्युद्देशकशयनादेश्च वस्तुतः धात्वर्थजन्यत्वात् स्थितौ शयनादौ च जन्यत्वारोपः क्रियते। इदं फलस्वरूपं नवीनमतमनुसृत्य परिष्कृतं। प्राचीनानां मते तु कर्तृवाच्यस्थले कर्मवाच्यस्थले च समानः बोधः इति धात्वर्थमतसंग्रहकथनवेलायाम् अस्माभिः उक्तमेव। अत्र फललक्षणे अंशद्वयं भवति। तन्निवेशेन यत्फलितं तदुक्तं ग्रन्थकारेण विभागजन्यसंयोगः पतधात्वर्थः। अत्र विभागे फलत्वस्य अतिव्याप्तिवारणाय तद्धात्वर्थजन्यत्वे सति इति विशेषणदलं दत्तं। विभागश्च न पतधात्वर्थजन्यः तद्धात्वर्थजन्यत्वे सति इति निवेशाभावे तु विभागस्यापि फलत्वं स्यात्। तथा सति तदाश्रयस्य वृक्षादेरपि कर्मत्वापत्य अपादानत्व अनापत्य वृक्षात् पतति इति प्रयोगः न स्यात्। नाम कर्मत्वं न स्यात्। तथा चेत् कर्मत्व तद्धात्वर्थजन्यत्वे सति इति निवेशाभावे तु विभागस्यापि फलत्वं स्यात्। तथा सति तदाश्रयस्य वृक्षादेरपि कर्मत्वापत्य अपादानत्व अनापत्य। नाम कर्मत्वापत्य इत्युक्ते कर्मत्वं तत्र स्यात्। तथा चेत् कर्मणि द्वितीया इति द्वितीया स्यात्। द्वितीयायाः आपत्तिः अपादानत्व अनापत्य पंचम्याः नाम अनवसरः इति कृत्वा वृक्षात् पतति इति प्रयोगः न स्यात्। एवमेव संयोगस्य फलत्ववारणाय विशेष्यदलम्। अन्यथा पतधात्वर्थ विभागजन्यत्वात् संयोगस्य फलत्वापत्य तदाश्रयस्य भूम्यादेहे कर्मत्वापत्तिः। एवञ्च भूमौ पतति इति प्रयोगोऽपि न स्यात्। इत्थं फलस्य लक्षणमुक्तं। सम्प्रति व्यापारलक्षणमुच्यते। तत्र व्यापारलक्षणं तु व्यापारत्वञ्च धात्वर्थफलजनकत्वे सति धातुवाच्यत्वम् इति लिखितं मूले। किं लिखितं? व्यापारत्वञ्च धात्वर्थफलजनकत्वे सति धातुवाच्यत्वम्। पचति इत्यादौ विक्लित्यादि धात्वर्थफलं तस्य जनकः पूत्कारादि व्यापारः स च पच्यादि धातुवाच्यश्च। अत्र विक्लित्यादिफलजनकत्वं फूत्कारादि व्यापारे तत्वे सति पच्यादिधातुवाच्यत्वञ्च फूत्कारादि व्यापारे इति लक्षणसमन्वयः। अत्रापि लक्षणे अंशद्वयम्। तत्र धातुवाच्यत्वस्य फलेऽपि सत्वे फले अतिव्याप्तिवारणाय धात्वर्थफलजनकत्वे सति इति सत्यन्तं विशेषणदलं दत्तम्। एवञ्च स्वस्य स्वजनकत्वाभावात् न तत्र दोषः। धात्वर्थफलजनकत्वे इत्येतावन्मात्रोक्तौ काष्ठैः तण्डुलं पचति इत्यादौ काष्ठवह्न्यादिकरणानामपि व्यापारस्य फलजनकत्वात् तत्र अतिव्याप्तिः स्यात्। तथा सति तत्र तृतीयाद्यनापत्तिः। नाम तृतीया तत्र न भवति, करणत्वं तेषां न भवति इत्यर्थः। अतः तद्वारणाय धातुवाच्यत्वम् इत्यपि देयम्। पच्यादिधात्वर्थफलं विक्लित्तिः तज्जनकं काष्ठादीनामपि वर्तते। तथापि पच्यादिधातुवाच्यत्वं तु काष्ठादिगत प्रज्वलनादि व्यापाराणां नैव भवति। अतः तत्र नातिव्याप्तिः। यदा तु काष्ठादिगत व्यापाराणां धात्वर्थ विवक्षया तथा इष्यते तदानीम् इष्टमेव तेषामपि व्यापारत्वं। तेन काष्ठं पचति स्थाली पचति इत्यादि प्रयोगाः संगच्छन्ते इति अन्यः विषयः। एवञ्च काष्ठगत व्यापाराणां धात्वर्थ विवक्षा भवति तदानीं तु स्थाली पचति काष्ठं पचति काष्ठानि पचन्ति एवम् अनया रीत्या प्रयोगाः भवन्ति। तत्सर्वम् अस्ति एव। सम्प्रति फलानुकूलः यत्नसहितो व्यापारः इति धात्वर्थलक्षणे अनुकूलं पदमागतम्। तत्र अनुकूलत्वञ्च किमिति जिज्ञासा भवति। तत्र अनुकूलत्वञ्च किमिति जिज्ञासा भवति। तदुच्यते अनुकूलत्वं नाम संसर्गः। अनुकूलत्वञ्च फलनिष्ठजन्यता निरूपित जनकत्वम्। अत्र संसर्गो नाम फलव्यापारयोः जन्यजनकता रूप संसर्गः। फलस्य जन्यत्वं व्यापारस्य च जनकत्वम् इति तयोः जन्यजनकता रूप पारस्परिक संबंधत्वमेव अनुकूलत्वम् इति। तन्निरूपितं फलं नाम विकृतिः
तन्निष्ठाया जन्यता तन्निरूपित जनकत्वम् उत्पादकत्वं फूत्कारादि व्यापारे इति समन्वयः। अधुना व्यापार मुख्य विशेषक शाब्दबोधः शाब्दिकैः अंगीक्रियते, तत्र प्रमाणमुच्यते। शाब्दिकैः अस्माभिः व्यापार मुख्य विशेषक शाब्दबोधः अंगीक्रियते, तत्र फलं व्यापारश्च धात्वर्थः। वैयाकरणैः नाम शाब्दिकैः अस्माभिः व्यापार मुख्य विशेषक शाब्दबोधः स्वीक्रियते, तत्र फलं व्यापारश्च धात्वर्थः, धातुश्च प्रकृतिः। एवं सति प्रकृति प्रत्ययौ सहार्थं ब्रूते तयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायेन प्रत्ययार्थस्य प्राधान्यात् कथं प्रकृत्यर्थस्य व्यापारस्य प्राधान्यम् उच्यते इति चेत् व्यापारस्य प्राधान्यम् इति कथने अस्ति बीजं। भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति यास्कवचनम्। अस्य अयमर्थः भाव्यते अनेन इति भावः नाम व्यापारः, भाव्यत्येनम् इति फलं भावः, सः प्रधानं यस्मिन् तत् भाव प्रधानं नाम भावः प्रधानं यस्मिन् इति बहुव्रीहि यत्र स्वीकृतः। कर्तृवाच्ये व्यापारस्य कर्मवाच्ये फलस्य च प्राधान्यम् इत्यर्थः। अत्र निरुक्ते आख्यातम् उद्देश्यं भावप्रधानत्वं विधेयम् इति इत्यतः आख्यातं भावप्रधानमिति योजना कार्या। आख्यातं नाम तिङन्तं न तु प्रत्ययमात्रम्। एवमेव सत्त्वप्रधानानि इत्यत्र सत्त्वं नाम द्रव्यं प्रधानं यस्मिन् तत् सत्त्वप्रधानं, तानि सत्त्वप्रधानानि नामानि नाम सुबन्तानि। एवञ्च प्रकृत निरुक्तकृत यास्कवचनात् व्यापार मुख्य विशेषत्वम् आयातम्। पूर्व प्रकृति प्रत्ययार्थौ सहार्थं ब्रूत इत्यस्य अपवादवचनम् इदं भवति। तत्र भूषणे कौण्डभट्टेन उक्तं तिङर्थः कर्तृकर्म संख्या कालाः। तत्र आधाराधेय संबंधेन कर्ता व्यापारस्य विशेषणं, यतः व्यापारः कर्तरि आश्रितः। फलस्य कर्माश्रितत्वात् कर्म फलस्य विशेषणं। संख्या कर्तृप्रत्यये कर्तरि, कर्म प्रत्यये कर्मणि विशेषणं समान प्रत्यय उपात्तत्वात्। इत्थं आख्याताद् यः शाब्दबोधः भवति स व्यापार प्रधानः। यस्य संख्या विशिष्ट कारकं विशेषणं भवति, कर्तृवाच्ये तु कर्ता, कर्मवाच्ये तु कर्म व्यापारस्य विशेषणे भवतः। एतदतिरिक्तं कालोऽपि व्यापारस्य विशेषणं। कर्तृवाच्ये भाववाच्ये च क्रिया प्राधान्यं, कर्मवाच्ये तु फलस्य प्राधान्यं। कर्तृवाच्ये फलमपि व्यापार विशेषणम् इति प्रतिपादितमेव एतावता भूषणकारमतं यदासीत्। अधुना नागेशः स्वयं किं कथयति धात्वर्थ विषये तदधुना जानीमः। एतावता यत् प्रतिपादितं तद् दीक्षितानुयायिनां कौण्डभट्टादीनां मतमासीत्, परन्तु तन्मते क्वचित् अस्वारस्यं प्रकटयति ग्रन्थकारः नागेशः। कुत्र अस्वारस्यम् इति भेदं स्पष्टं वयं जानीमः। अधुना धातोः फले व्यापारे च न पृथक् शक्तिः, तैः पृथक् शक्तिः इत्युक्तम्। एतैः फले व्यापारे च न पृथक् शक्तिः उद्देश्य विधेय भावेन अन्वयापत्तिः तयोः स्यात्। क्वचित् तु व्यापारस्य उद्देश्यत्वं फलस्य विधेयत्वं, क्वचिच्च फलस्य उद्देश्यत्वं व्यापारस्य च विधेयत्वं। यतः द्वयोरपि पृथक् शक्तित्व स्वीकारे उद्देश्य विधेय भाव स्थितिः तयोः स्वाभाविकी एव। किंच एकपदे व्युत्पत्तिद्वय कल्पनम् अति गौरवम्। तथा हि यदा व्यापारस्य मुख्यत्वं फलस्य गौणत्वं, तदा फल विशेषणक व्यापार बोधे कर्तृप्रत्यय समभिव्याहृत धातुजन्योपस्थितिः कारणम्। यदा तु फलस्य मुख्यत्वं व्यापारस्य च गौणत्वं, तदा व्यापार विशेषणक फलबोधे कर्म प्रत्यय समभिव्याहृत धातुजन्योपस्थितिः कारणमिति कार्यकारण भाव द्वयकल्पनं गौरवाय। एवमेव धातोः फले व्यापारे च अर्थद्वये शक्तिकल्पनमपि गौरवाय भवति। तद्धि
बोधजनगतामेव शक्तिं अंगीकुर्वतां तेषां धातोः अर्थद्वय स्वीकारे बोधजनकत्व संबंध द्वय कल्पनम अति गौरवम। तस्मात् फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने फले च धातूनां शक्तिः। नाम प्राचीनानां मध्ये बोधजनकत्वमेव शक्तिः इति वर्तते। नव्यानां मते तु पदपदार्थयोः सम्बन्धः संकेतः इति तत्र पातंजल महाभाष्ये उक्तं, तदस्माभिः प्रथमप्रकरणे एव तत्र निरूपितमासीत्। अत्र तु बोधजनकतामेव शक्तिम् अंगीकुर्वतां तेषां प्राचीनानां मते धातोः अर्थद्वय स्वीकारे नाम शक्ति स्वीकारे बोधजनकत्व संबंधद्वय कल्पनमपि कर्तव्यमिति अति गौरवं भवति। अतएव फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने फले च धातूनां शक्तिः इति नव्यानां मतम्। न च विशिष्टे शक्ति स्वीकारात् विनिगमनाविर्हात् सर्वत्र उभय विशेष्यक बोधापत्तिरिति वाच्यम्। कथनस्य अयम् अभिप्रायः, नाम यदि विशिष्टे शक्ति स्वीक्रियते तर्हि तत्र विनिगमकं नास्ति खलु। तर्हि कदाचित् फलस्य विशेषणत्वं क्वचित् व्यापारस्य विशेषणत्वम् इति कथं वा ज्ञातव्यमिति कृत्वा सर्वत्रापि उभय विशेष्यक बोधापत्तिः स्यात् इत्युक्ते न तथा। कर्तृकर्मार्थक तत्तत् प्रत्यय समभिव्याहारस्य च तत्तद्बोधे नियामकत्वात्। नाम यदा कर्तृप्रत्ययः भवति यदा च कर्म प्रत्ययः भवति तत्समभिव्याहारस्यैव तद्बोधे नियामकत्वम् अस्ति इति, तादृशबोधं प्रति नियामकत्वम् अस्ति इति तत्र एतादृशक्लेशः नास्ति। एतेन न सर्वत्र उभय विशेष्यक बोधापत्तिरिति सर्वं सुस्थम् इत्यनया रीत्या नागेशेन प्राचीनानां मते दोषमुद्भाव्य स्वमते फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने फले च धातोः शक्तिः इति युक्तिपूर्वकं प्रतिपादितम्। एवञ्च एतावता धात्वर्थ निरूपणाख्ये अस्मिन् पाठे भवद्भिः ज्ञातविषयस्य सारः यः भवति सः कथ्यते अधुना। आदौ समेषामपि शब्दानां धातुमूलकत्वं कथमिति प्रतिपाद्य, यतोहि ग्रन्थकारस्य प्रतिज्ञा आसीत्। प्रतिज्ञावचनं तत्र प्रथम पंक्तिः भवति, प्रथमं वाक्यं भवति किं, सकल शब्द मूलभूतत्वात् धात्वर्थो निरूप्यते इति। अतः तस्याः पंक्तेः संगति करणं कथं भवति, संगतिः कथं भवति इति कथनाय अस्माभिः समेषामपि शब्दानां धातुमूलकत्वं कथम् इत्यादिकं तत्र भाष्यप्रामाण्यम् अपि उपन्यस्तं। भाष्यप्रमाणं किम् आसीत् इत्युक्ते तत्र उणादयो बहुलम् इति सूत्रे सर्वं नाम च धातुजमाः शकटस्य च तोकम् इति वचनम्, एवमेव यास्ककृतवचनं तत्सर्वं प्रमाणत्वेन उपन्यस्तं। ततः कोऽसौ नाम धात्वर्थः इति प्रकृतविषयं प्रति अस्माभिः आगतं। तत्र को नाम धात्वर्थ इति जिज्ञासायां भिन्न भिन्न शास्त्रकाराणां मतसंग्रह पुरस्सरं सर्वप्रथमं वैयाकरणेष्वेव मतभेदं प्रदर्शयितुं ग्रन्थकारः यतते। तत्र आदौ दीक्षित अनुयायिनां कौण्डभट्टादीनां प्राचीनानां मतं प्रस्तुतवान् सः। तत्र फलानुकूलो यत्नसहितो व्यापारो धात्वर्थः इत्युक्तम्। अयं च अनुवादः कौण्डभट्टकृत भूषणग्रन्थे तत्कृत भट्टोजिदीक्षित कारिका व्याख्यानस्य भवति। सा च कारिका प्रसिद्धैव भवति, भवद्भिरपि ज्ञायते। फलव्यापारयोर्धातुः आश्रयेतु तिङ्गः स्मृताः फले प्रधानं व्यापारः तिङ्गर्थस्तु विशेषणम् इति। तत्र फलत्वञ्च नाम फलव्यापारयो धातुः इत्युक्तं खलु। तत्र फलानुकूलो यत्नसहितो व्यापारः धात्वर्थ इति कृत्वा किं नाम फलत्वं किं नाम व्यापारत्वम् इति यानि पदानि आगतानि, पुनः तत्र अनुकूलत्वं नाम किम् इति एतत् सर्वमपि यत् कथितं तत् संक्षेपेण पुनः कथयामि। फलत्वञ्च तद्धात्वर्थजन्यत्वे सति कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारतावत्वम्। तत्र विभागजन्य संयोगादि रूपे पतत्यादि धात्वर्थे विभाग संयोगयोः फलत्ववारणाय उभयम्। कर्म प्रत्यय समभिव्याहारे तु फलस्य विशेष्यता, व्यापारत्वञ्च धात्वर्थफलजनकत्वे सति धातुवाच्यत्वम्, अनुकूलत्वं संसर्गः, अनुकूलत्वञ्च फलनिष्ठजन्यता निरूपित जनकत्वम्।
तत्र अस्माभिः पाठे लक्षणसमन्वयोऽपि कृतः आसीत्। अतः परं शाब्दिकनये व्यापारमुख्यविशेषकशाब्दबोधः भवति। तत्र किं प्रमाणम् इति भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तवचनं तत्र प्रमाणं भवति। इदं हि निरुक्तवचनं नाम भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्यैव प्राधान्यम् इति पूर्ववचनमस्ति, तस्य अपवादवचनम् इदं भवति। तत्र तिङ्वाच्यं संख्याविशिष्टकारकं कालश्च व्यापारविशेषणम् इत्थं भूषणकारादीनां मतमनूद्य नागेशः खण्डयति। फलव्यापारयोः धातोः पृथक् शक्तौ उद्देश्यविधेय भावेन अन्वयापत्तिः तयोः स्यात्। यतो हि प्राचीनैः कुत्र शक्ति स्वीकृता इत्युक्ते पृथक् शक्ति स्वीकृता फलव्यापारयोः इति द्विवचननिर्देशात्। नागेशेन तु पृथक् शक्ति स्वीकारे उद्देश्यविधेय भावेन अन्वयापत्तिः तयोः स्यात् इति कृत्वा पृथगुपस्थितयोः तथा अन्वयस्य औत्सर्गिकत्वात् इति प्रमाणमपि उक्तम्। किञ्च एकपदे व्युत्पत्तिद्वयकल्पने अतिगौरवं भवति। तथा हि व्यापारविशेषणकफलबोधे कर्मप्रत्ययसमभिव्याहृत धातुजन्योपस्थितिः कारणं, फलविशेषणकव्यापारबोधे कर्तृप्रत्ययसमभिव्याहृत धातुजन्योपस्थितिः कारणम् इत्यादि रीत्या दोषानुद्भाव्य फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने फले च धातूनां शक्तिरिति स्वसिद्धान्तम् उपस्थापयामास नागेशः। तत्र शाब्दबोधे वैलक्षण्यम् आसीत्, तदपि अस्माभिः मतसंग्रहः सर्वेषां शास्त्रकाराणां मतसंग्रहः आदवेव प्रदर्शितः। तत्र भेदोऽपि प्रदर्शितः। प्राचां नाम दीक्षितादीनां कर्तृप्रत्ययस्थले कर्मप्रत्ययस्थले उभयत्रापि नाम कर्तृवाच्ये कर्मवाच्ये च उभयत्रापि समानः शाब्दबोधः। अत्र तु विपरीततया नाम कर्मवाच्ये अत्र एकत्र व्यापारस्य विशेषत्वम् एकत्र फलस्य विशेषत्वम् इति भेदः तत्र प्रदर्शितः। अनया रीत्या नागेशमत निरूपणेन समाप्त अयं पाठः। शुभमस्तु।